नमः सर्वेभ्यः। अद्य वयं सर्वे देवालयस्य विषये सम्भाषणं पश्यामः। हरिः ओम्। नमस्ते, अहं भुवनेश्वरी। नमस्ते, अहम् उमामहेश्वरी। भवती कुशलिनी वा? आम्, अहं कुशलिनी। भवती अद्य देवालयं गच्छति वा? आम्, अहं देवालयं गच्छामि। भवती कुत्र अस्ति? किं करोति? अहमपि देवालये अस्मि। अहं भक्ता। अहं श्लोकं पठामि। एवं वा? सन्तोषस्य विषयः। देवालयः कथम् अस्ति? देवालयः सुन्दरः अस्ति। वृक्षाः सन्ति, वृक्षेषु पुष्पाणि सन्ति। भक्ताः सम्यक् श्लोकं पठन्ति। गुरुः सम्यक् पाठयति च। अद्य किं विशेषः? किं श्लोकं पठन्ति? अद्य एकादशी व्रतम्। तस्य व्रतस्य कृते वयं सर्वे विष्णुसहस्रनाम पारायणं कुर्मः। पारायणस्य आरम्भः कदा कृतवन्तः? वयं प्रातःकाले 8:00 पारायणस्य आरम्भः कृतवन्तः। देवालये कति जनाः सन्ति? देवालये बहु जनाः सन्ति। पूजां कदा समाप्तं भविष्यति? पूजां 9:00 समाप्तं भविष्यति। समयः अतीतः, अहं गृहं गच्छामि। तर्हि वयं पुनः मिलामः। धन्यवादः।